ओं श्री गुरुभ्यो नमः। अर्जुनकृत श्री दुर्गास्तुतिः। ॐ ह्रीं दुं दुर्गायै नमः। नमस्ते सिद्धसेनानी आर्ये मन्दरवासिनी कुमारी काली कापाली कपिले कृष्णपिङ्गले भद्रकाली नमस्तुभ्यं महाकाली नमोऽस्तु ते। चण्डी चण्डे नमस्तुभ्यं तारिणी वरवर्णिनी कात्यायनी महाभागे कराळी विजये जये सिखिपिञ्चध्वजधरे नानाभरणभूषिते अट्टशूलप्रहरणे खड्गकेटकधारिणी गोपेन्द्रस्यानुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषासुप्रिये नित्यं कौशिकी पीतवासिनी अट्टहासे कोकमुखे नमस्तेस्तु शिवप्रिये। उमे शाकम्भरी श्वेते कृष्णे कैटभनाशिनी हिरण्याक्षी विरूपाक्षी सुधूम्राक्षी नमोऽस्तु ते। वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसी जम्बूकटकचैत्येषु नित्यं सन्निहितालये त्वं ब्रह्मविद्या विद्यानां महानिद्रा च देहिनां स्कन्दमातार्भगवती दुर्गे कान्तारवासिनी। स्वाहाकारा स्वधा चैव कला काष्ठा सरस्वती सावित्री वेदमाता च तथा वेदान्त उच्यते। कान्तारभयदुर्गेषु भक्तानां नीलयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान्। त्वं जम्भनी मोहिनी च माया ह्रीं श्रीस्तथैव च सन्ध्या प्रभावती चैव सावित्री जननी तथा। तुष्टिपुष्टिर्धृतिर्दीप्तिश्चन्द्रादित्यविवर्धिनी भूतिर्भूतिमतां सङ्ख्ये वीक्षसे सिद्धचारणैः स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना जयो भवतु मे नित्यं त्वत्प्रसादाध्रनाजिरे। ఈ వీడియో కనుక మీకు నచ్చితే please like, share and subscribe. Thank you.